പഞ്ചായത്ത് ഓഫീസിന് സമീപം ഫോൺ തിരുവല്ല ഒമ്പത് പൂജ്യം ഏഴ് ശ്രീഗണപതി ഓം ശ്രീ ശ്രീഗുരവീ നമ ശാന്താരം ഭുജഗശയം പത്മനാഭം സുരേശം വിശ്വാധാരം ഗഗനസദൃശം മേഘവർണം ലക്ഷ്മീകാന്തം കമലനയനം യോഗീർത്യാനഗമ്യം വന്ദേ വിഷ്ണുഭവ പരിഹരം സർവോകൈകാഥം നാരായണീയം ദശകമാർ വിരാൾസ്വരുപവർണ്ണനം एवं च दुर्दश जगन्म गतस्य पादाळमीश तव पादतलं वदन्ति पादोर्ध्वे ते गुल्फद्वयं खलु महातलमद्भुधात्मन् जङ्घे तलातलमधूसुतलं च जानु किञ्जोरुभागयुगलं वितलातले द्वे क्षोणीतलं जगनमम्बरमङ्गनाभिवक्षश्च शक्रनिलयस्तव चक्रवाणी ग्रीवामगस्तव मुखं च जनस्तवस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयदनो जगदाशिरैरवि अन्यैर्निबद्धवबुषे भगवन् you <laughs> ब्रह्मरेन्द्रपदमीश्वर विश्वगन्ध चन्दांसि केशवघनास्तव केशपाशा उल्लासिचिल्लियुगलं द्रुहिणस्य गेहं भक्ष्माणि रात्रिदिवसौ सविदा च नेत्रे निःशेषवीश्वरजना च कडाक्ष मोक्ष कर्णौ दिशोष्ययुगलं दव नासिगे द्वे लोभत्रवे च भगवन्नधरोत्तरोष्टौ तारागणाश्चरदना शमनश्च दंष्ट्रा मायाविलासहसितं श्वसिदं समीरो जिह्वाजलं वजनमेषचगुन्दभक्ति सिद्धादया स्वरगणामुखरन्ध्रमग्नि देवाभुजास्तनयुगं तव धर्मदेव पृष्टं त्वधर्म इह देवमनः सुधांशु अव्यक्तमेव भुजमं अम्बुजमम्बुजाक्ष कुक्षिः वसनं तु सन्धि शेफप्रजापदि रसौ वृषणौ च मित्र श्रोणिस्थलं मृगगणापदयोर्नखास्ते हस्त्युष्ठसैन्दवमुखागमनं तु काल विप्रादिवर्णभवनं वदनाब्जबाहु चारूरुयुग्मचरणं करुणाम्बुधेते संसारचक्रमयि चक्रधरक्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैला नाड्यः ईदृग्जगन्मयवबुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्दरात्मवभुषे विमलात्मने ते वादालयाधिवा नमोऽस्तु निरुन्धिरोगान् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द